नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। मायाकल्पित मातृता मुखमृषाद्वैत प्रपंचाश्रयः सत्यज्ञान सुखात्मक श्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। प्रतिकर्म व्यवस्थोपपादनावसरे न्यायामृतकारैः आक्षिप्तानां केषाञ्चित् प्रश्नानां समाधानमस्माभिः दृष्टमस्ति। गते पाठे जातिरूपाः केचन आक्षेपाः आसन्। इत्युक्ते उदाहरणार्थम् एकं स्मारयामि। यदि ज्ञानरूपान्तःकरणवृत्तिः विषयदेशपर्यन्तं गच्छति तर्हि इच्छाद्वेषादयः वृत्तयः कुतो न गच्छन्ति इति कश्चित् जातिरूपः प्रश्नः वर्तते। तस्य समाधानम् उक्तम्। धीत्वजातिमत्या वृत्त्या किञ्चित् यथा प्रकाशनीयं वर्तते तद्वत् इच्छया किमपि न प्रकाशनीयम्, अतः इच्छायाः गमनं नैव स्वीकर्तव्यम्। एवमेव अन्यः एकः प्रश्नः आसीत्। चक्षुरिन्द्रियस्य तु नियतचक्षुरिन्द्रियस्य किञ्चित् गोलकं वर्तते, तेन नियतगोलकेन मनः बहिर्गन्तुं शक्नोति। त्वगिन्द्रियस्थले इत्युक्ते स्पार्शनप्रत्यक्षं जायेत चेत् अन्तःकरणं केन द्वारेण गच्छति इति प्रश्नः। तत्र समाधानमुक्तं। प्रत्येकम् इन्द्रियस्य किञ्चित् गोलकं वर्तते एव। यथा चक्षुरिन्द्रियस्य गोलकं वर्तते तद्वत् त्वगिन्द्रियस्यापि किञ्चित् गोलकं वर्तते। तेन गोलकेनैव मनः बहिर्विषयेण सह संयोगं प्राप्तुं शक्नोति। वस्तुतः स्पार्शनप्रत्यक्षस्थले मनसः बहिर्गमनं नैव अपेक्षितम् अस्ति, विषयस्य त्वगिन्द्रियपर्यन्तम् आगमनम् अपेक्षितम् अस्ति। एवं रूपेण केचन प्रश्नाः गतकक्ष्यायाम् अस्माभिः दृष्टाः, सिद्ध्यनुसारेण तत्समाधानं च अवलोकितम्। अद्य प्रकारान्तरेण एकः प्रश्नो वर्तते। घटेन्द्रियसन्निकर्षे जाते सति चक्षुर्द्वारा मनः घटपर्यन्तं गत्वा घटाकारेण परिणमते, स एव परिणामः घटाकारवृत्तिरित्युच्यते इत्यादि प्रक्रिया अस्माभिः ज्ञायते। तत्र न्यायामृतकारैः प्रश्नः क्रियते, वृत्तेः तदाकारत्वं नाम किम् इति। घटाकारान्तःकरणवृत्तिः, पटाकारान्तःकरणवृत्तिः, अखण्डाकारान्तःकरणवृत्तिः इत्यादि पदैः या वृत्तिर्व्यपदिश्यते, काचिद्वृत्तिर्घटाकारा भवति, काचिद्वृत्तिः पटाकारा भवति, काचिदखण्डाकारा भवति। तर्हि वृत्तेः तत्तदाकारत्वं नाम किम् इति। वृत्तेः तदाकारत्वं नाम किम् इति न्यायामृतकारैः प्रश्नः क्रियते। स्वयमेव किञ्चित् समाधानं वक्तुं प्रयासश्च क्रियते। पश्यन्तु, वृत्तेस्तदाकारत्वम् इत्युक्ते तद्विषयकत्वम् इति वक्तुं शक्यते वा? वृत्तेः घटाकारत्वं नाम घटविषयकत्वम्। घटाकारा वृत्तिः इत्यस्य घटविषयिणी वृत्तिः इति वक्तुं शक्यते वा इति न्यायामृतकारैः स्वयमेव अयं विकल्पः उत्थापितः।
स्वयमेव वेदान्तमतरीत्या इदं न उचितम् इति समाधानम् अपि वदति। पश्यन्तु, प्रश्नः कः? वृत्तेः तदाकारत्वं नाम किम् इति प्रश्नः। तद्विषयकत्वं तदाकारत्वम् इति उत्तरं वक्तुं शक्यते वा इत्युक्ते इदम् उत्तरं समीचीनं न। कुतः इत्युक्ते इतः प्राक् एव दृग्दृश्यसम्बन्धभङ्गः इति एकं प्रकरणम् अस्ति। प्रायः अस्माकं पाठ्यक्रमे तत् प्रकरणं नास्ति। तस्मिन् प्रकरणे दृग्दृश्ययोः वास्तविकः सम्बन्धः न उपपद्यते इति विस्तरेण निरूपितं वर्तते। अतः दृग्दृश्ययोः आध्यासिकः सम्बन्धः स्वीकर्तव्यः इति तत्र सिद्धान्तितम्। तत्र वास्तविकः सम्बन्धः कः भवितुमर्हति इति बहवः विकल्पाः न्यायामृतकारैः प्रदर्शिताः आसन्। तत्र दृग्दृश्ययोः कः सम्बन्धः इत्युक्ते विषयविषयीभावः इत्यपि एकः विकल्पः आसीत्, किन्तु तस्य खण्डनं सिद्धिकारैः कृतं वर्तते। तर्हि वृत्तेस्तदाकारत्वं नाम तद्विषयकत्वम् इति न वक्तव्यं त्वया वेदान्तिना, त्वयैव विषयत्वस्य खण्डनं कृतं खलु। तर्हि इदं वक्तुं न शक्यते। वृत्तेस्तदाकारत्वं नाम तद्विषयकत्वम् इति न, त्वयैव तस्य निरासः कृतः अस्ति। अस्तु, अन्यत् वृत्तेः तदाकारत्वं नाम तस्मिन् विषये चैतन्य उपराग योग्यत्व आपादकत्वम् इति भवतु। वृत्तेः घटाकारत्वं नाम घटे चैतन्योपराग संपादकत्वम्। वृत्तेः घटाकारत्वं नाम घटे चैतन्योपराग संपादकत्वम्। वृत्तिः किं करोति? इयं घटाकारा वृत्तिः इत्यस्य कोऽर्थः? अनया वृत्त्या घटस्य चैतन्योपराग संपादितः इत्याशयः। अहं तस्य पदस्य अर्थं वक्तुं प्रयासं कुर्वन्नस्मि, सिद्धान्तं न वदन्नस्मि। वृत्तेस्तदाकारत्वं नाम किम्? तस्मिन् चैतन्योपराग संपादकत्वम् इति वा इत्यादि विकल्पाः सन्ति। तस्य विकल्पस्य अर्थं वक्तुम् अहं प्रयासं कुर्वन्नस्मि। यदाकारा वृत्तिर्जायते सा वृत्तिः तस्मिन् तस्मिन् विषये चैतन्य उपराग योग्यतां संपादयति इति आशयो वा इति विकल्पः क्रियते। वृत्तेस्तदाकारत्वं नाम चैतन्योपराग योग्यता संपादकत्वम् इति एकः विकल्पः अस्ति। अथवा अन्यः अपि एकः विकल्पः अस्ति, तद्विषयक अज्ञान अभिभावकत्वम् इति। पश्यन्तु, घटाकारा वृत्तिर्जायते, वृत्तेः घटाकारत्वं वर्तते इत्युक्ते घटविषयक अज्ञान अभिभावकत्वं वर्तते इत्याशयः। वृत्तौ घटाकारत्वं वर्तते इत्यस्य वृत्तौ घटाज्ञान अभिभावकत्वं वर्तते। वृत्तौ यत् घटाज्ञान अभिभावकत्वं तदेव वृत्तेः घटाकारत्वम् इति वक्तुं शक्यते वा इति द्वेधा पुनरपि विकल्पः। वृत्तेस्तदाकारत्वं नाम किं? तद्विषयकत्वं न, त्वयैव अस्य निरासः कृतः। तर्हि वृत्तेः तदाकारत्वं नाम चैतन्य उपराग योग्यता आपादकत्वम् इति वा स्यात्, तदज्ञान निवर्तकत्वम् इति अभिभावकत्वम् इति वा स्यात् इति द्वेधा विकल्पः कृतः। किन्तु उभयम् अपि न सम्भवति इति न्यायामृतकाराः एव समाधानं वदन्ति। कुतः इत्युक्ते वृत्तेः तदाकारत्वं नाम किम् इति प्रश्नः। यदि उत्तरमुच्यते वृत्तेः तदाकारत्वं नाम चैतन्य उपराग योग्यता संपादकत्वम् अथवा तद्विषयक अज्ञान अभिभावकत्वम् इति उत्तरम् उच्यते चेत् कः दोषः?
प्रयोज्य प्रयोजकयोः ऐक्यं स्यात् इति दोषः अस्ति। सम्यक् पश्यन्तु, निरूपणं करोमि अहम्। वृत्तेः तदाकारत्वं तस्मिन् विषये चैतन्योपरागयोग्यत्वं सम्पादयति। सम्यक् श्रूयताम्। वृत्तेः घटाकारत्वं न वृत्तेः घटाकारत्वम् अस्ति चेत् घटे चैतन्य उपराग योग्यता सम्पाद्यते। वृत्तेः घटाकारत्वम् अस्ति चेत् घटादौ चैतन्योपराग योग्यता सम्पादकत्वं वृत्त्या कृतं। वृत्त्या इदं सम्पादितं। घटस्य चैतन्योपराग योग्यता वृत्त्या सम्पादिता। तर्हि वृत्तेः घटाकारत्वं प्रयोजकं। घटादौ चैतन्योपराग योग्यता प्रयोज्या। तर्हि यदेव प्रयोजकं तदेव प्रयोज्यम् इति वक्तुं शक्यते वा? न। इदानीं प्रश्नः कः? वृत्तेस्तदाकारत्वं नाम किम् इति प्रश्नः। वृत्तेस्तदाकारत्वं तु प्रयोजकं। तेन प्रयोज्यं किमस्ति? घटादौ चैतन्योपराग योग्यता सम्पादकत्वम् इदं प्रयोज्यं वर्तते। तर्हि वृत्तेः घटाकारत्वम् अस्ति चेत् घटादौ चैतन्य उपराग सम्पादन उपराग योग्यता सम्पादकत्वम् अस्ति इत्याशयः। किञ्चित् मया अन्यथा उक्तं। वृत्तेः घटाकारत्वम् अस्ति चेत् घटादौ चैतन्योपराग योग्यता भवति। वृत्तेः घटाकारत्वम् अस्ति चेत् घटादौ चैतन्योपराग योग्यता वर्तते। सा योग्यता केन सम्पादिता? घटाकार वृत्त्या सम्पादिता। तर्हि वृत्तेः घटाकारत्वं प्रयोजकं। प्रयोज्यं किं? घटादौ चैतन्योपराग योग्यता इदं प्रयोज्यं। तर्हि प्रयोज्य प्रयोजकयोः ऐक्यं कथं वक्तुं शक्यते? एवमेव द्वितीयस्थलेपि वृत्तेः घटाकारत्वम् अस्ति चेत् घटविषयक अज्ञानं निवर्तते। वृत्तेः घटाकारत्वम् अस्ति चेत् घटाज्ञानम् अभिभूतं भवति। वृत्तेः घटाकारत्वम् इज इक्वल टू घटाज्ञान निवर्तन योग्यत्वम् इति न अर्थः। वृत्तेः घटाकारत्वम् अस्ति चेत् इदं प्रयोजकं। पुनः वृत्तेः तदाकारत्वं प्रयोजकं, तद्विषयक अज्ञान अभिभावकत्वं प्रयोज्यं। तर्हि वृत्तेस्तदाकारत्वं नाम यदेव प्रयोजकं तदेव प्रयोज्यमिति नैव मन्तव्यम्। तर्हि इदं द्वयमपि न सम्भवति इति न्यायामृतकारैः निरूप्यते। तर्हि वृत्तेस्तदाकारत्वं नाम किम् इति सिद्धान्तिना पृथक् वक्तव्यम्। तदर्थम् आरम्भः वर्तते। पश्यन्तु। ननु वृत्तेस्तदाकारत्वं न तावत् तद्विषयकत्वं। कुत्रचित् पुस्तके तद्विषयत्वम् इति अस्ति, दोषो नास्ति। कप् प्रत्ययः अस्ति चेत् स्पष्टप्रतिपत्तिर्भवति, बहुव्रीहिसमासः इति ज्ञातुं शक्यते। तदभावेपि अर्थे वैलक्षण्यं न आयाति। ननु वृत्तेस्तदाकारत्वं न तावत् तद्विषयकत्वं। कुतः? त्वयैव निरासात्। त्वयैव विषयविषयीभावसम्बन्धस्य निरासः कृतः वर्तते दृग्दृश्यसम्बन्धभङ्गः इति प्रकरणे। अस्तु, तर्हि द्वितीयं भवतु। नापि तस्मिन् घटादौ चैतन्योपरागयोग्यता आपादकत्वम्। इदमपि वृत्तेस्तद्विषय तदाकारत्वम् इति न च वाच्यं। कुतः इति अग्रे उच्यते। नापि तस्मिन् चैतन्योपरागयोग्यता आपादकत्वं तदज्ञान अभिभावकत्वं वा। इदं द्वयमपि न। कुतः? उभयोरपि तदाकारत्वप्रयोज्यत्वेन तत्त्व अयोगात्। एतदुभयं चैतन्य उपरागयोग्यता आपादकत्वं वा तदज्ञान अभिभावकत्वं वा एतदुभयं तदाकारत्वप्रयोज्यं। तदाकारत्वं तु प्रयोजकं। वृत्तेस्तदाकारत्वं प्रयोजकम्, एतदुभयं तदाकारत्वप्रयोज्यम्। अतः यत् प्रयोज्यं तस्य प्रयोजकत्वं न उपपद्यते। अतः तत्त्वायोगात्, तयोः तदाकारत्व अयोगात्। तदाकारत्वं प्रयोजकम्, एतदुभयं प्रयोज्यम्। अतः वृत्तेस्तदाकारत्वं किम् इत्युक्ते एतद्द्वयम् इति नैव वक्तुं शक्यते। तथा उच्यते चेत् प्रयोज्य प्रयोजकयोः अभेदः स्यात्। इदं न उचितम्। वृत्तेस्तदाकारत्वं प्रयोजकं, प्रयोज्यं किं? तद्विषयक अज्ञान अभिभावकत्वं,
तस्मिन् विषये चैतन्योपराग योग्यता सम्पादकत्वम् एतद्वयं प्रयोज्यं तदेव उच्यते उभयोरपि तदाकारत्व प्रयोज्यत्वेन तत्त्व अयोगात् तदाकारत्व अयोगात् तदाकारत्वम् अन्यादृशं वक्तव्यं विलक्षणं किञ्चित् वक्तव्यम् अस्तु तर्हि इदं भवतु घटाकारेण परिणमते इत्युक्ते किं स्यात् घटस्य कः आकारः पृथुबुध्नोदराद्याकृतिमान् घटः तर्हि वृत्तिरपि तदाकारेण परिणमते इत्युक्ते तादृशम् आकारं लभते इति स्वीकुर्मो वा इत्युक्ते न तथा स्वीकर्तुं न शक्यते इति अग्रिमपङ्क्त्या उच्यते नापि घटादिवत् पृथुबुध्नोदराद्याकारत्वं घटस्य पृथुबुध्नोद्याकारत्वं वर्तते तर्हि वृत्तिरूपज्ञानस्यापि तादृशः एव आकारो वर्तताम् इत्युक्ते इदं समीचीनं न घटस्य यादृशः आकारः ज्ञानस्यापि तादृशः एव आकारः इत्युक्ते विज्ञानवादप्रवेशः स्यात् विज्ञानवादिना तथा उच्यते किमित्युक्ते आन्तरं ज्ञानं बहिर्वदवभासते इति तदीयं मतं ज्ञानम् एव विषयाकारेण परिणमते विषयस्य यादृशः संस्थानविशेषः यादृशः अवयवविशेषः वर्तते ज्ञानमेव तदाकारेण परिणमते इति बौद्धानां मतम् अस्माकं तथा मतं नास्ति तर्हि तथा न वक्तव्यं किं न वक्तव्यं वृत्तेस्तदाकारत्वं नाम घटादिवत् पृथुबुध्नोदराद्याकारत्वम् इति नैव वक्तव्यं तथा सति साकारवादे अस्माकं प्रवेशः स्यात् साकारवादः इत्युक्ते साकारज्ञानवादः ज्ञानस्याप्याकारो वर्तते पृथुबुध्नोदरादिरूपः आकारः ज्ञानस्यापि वर्तते इति बौद्धाः वदन्ति विज्ञानवादिनः वदन्ति न वयं तदङ्गीकुर्मः तदेव उच्यते नापि घटादिवत् पृथुबुध्नोदराद्याकारत्वं कुतः साकारवादापातात् इत्युक्ते तस्मिन् वादे अस्माकं प्रवेशः स्यात् तन्मतप्रवेशः स्यात् इदं तु अनुचितं सिद्धान्तहानिर्भवति किञ्च अन्योपि दोषः अस्ति अयं दोषः मया प्रागपि उक्तः घटाकारेण परिणमते इति कथञ्चित् घटस्य यादृशः आकारः ज्ञानस्यापि तादृशो आकारः भवति इति वक्तुं शक्येतापि किन्तु रूपाकारेण परिणमते रसाकारेण परिणमते इति यदा वक्तव्यं तदानीं रूपादीनां को वा आकारः अवयवसंस्थानं नास्ति मूर्तद्रव्यं न तत् गुणाः किल रूपादयः तर्हि रूपी घटः इति ज्ञानं जातं चेत् रूपाकारान्तःकरणवृत्तिरस्ति इति वक्तव्यं रूपस्य को वा आकारः आकारपदेन भवदुक्तप्रकारेण संस्थानविशेषः स्वीकर्तव्यः चेत् संस्थानहीनं यत् रूपादिकं तदाकारेण वृत्तिः परिणमते इत्यस्य कोऽपि अर्थो न स्यात् इति वदन्ति संस्थानहीन जातिगुणादिवृत्तेः निराकारत्वप्रसङ्गात् घटत्वाकारा वृत्तिर्जाता घटत्वं जातिः किल तस्याः को आकारः एवमेव घटरूपाकारा वृत्तिर्जाता रूपस्य कः आकारः तर्हि रूपाकारा वृत्ति इत्युक्ते निराकारत्वं स्यात् तस्याः वृत्तेः यतोहि अवयवसंस्थानविशेषरूपः आकारः तत्र नास्ति एवम् आक्षेपो वर्तते किञ्च अन्योपि एकः दोषः यदि कस्यचित् समूहालम्बनात्मकं ज्ञानं जातम् इत्युक्ते इमौ घटपटौ इति मम पुरतः भूतले कश्चित् घटोपि स्थापितः कश्चित् पटोपि स्थापितः तद्दृष्ट्वा अहं वदामि इमौ घटपटौ इति इदानीम् एका वृत्तिः केन इदानीं घटाकारेण वर्तते वा पटाकारेण वर्तते वा यदि अवयवसंस्थानविशेषः इति स्वीकर्तव्यं तर्हि समूहालम्बने विरुद्धनानाप्रकारकत्वं स्यात् केन आकारेण वृत्तेः परिणामः इति वक्तुमेव न शक्यते इति क्लेशः अतः घटादिवत् पृथुबुध्नोद्याकारत्वं तदाकारत्वम् इति नैव मन्तव्यम् इति पश्यन्तु नापि घटादिवत् पृथुबुध्नोदराद्याकारत्वं साकारवादापातात् संस्थानहीन जातिगुणादिवृत्तेः निराकारत्वप्रसङ्गाच्च घटपटौ इति समूहालम्बने विरुद्धनानाकारत्वापत्तेश्च इति चेत् तर्हि पूर्वपक्षिणा बहवः विकल्पत्रयं कृतं त्रिष्वपि विकल्पेषु दूषणम् अभिहितं वर्तते इतः परं सिद्धान्तिना वक्तव्यं वृत्तेस्तदाकारत्वं नाम किम् इति सिद्धान्तिना वक्तव्यं तदर्थम् अग्रिमः ग्रन्थः अस्ति इति चेन्न अस्ति इत्यादि तद्विषयक व्यवहार प्रतिबंधक अज्ञान निवर्तन योग्यत्वस्य तत्सन्निकृष्टकरणजन्यत्वस्य वा तदाकार रूपत्वात्
तदुभयञ्च स्वकारणाधीनस्वभावविशेषात् इति। तर्हि वृत्तेस्तदाकारत्वं नाम किम् इति प्रश्नः। इदानीं तदाकारत्वम् इति स्थले घटाकारत्वम् इति अहं स्वीकरोमि बोधसौकर्याय। वृत्तेः घटाकारत्वं नाम किम्? घटोऽस्ति इति व्यवहारः मया कर्तव्यः। तादृशस्य व्यवहारस्य घटविषयकव्यवहारस्य प्रतिबन्धकीभूतं किञ्चित् अज्ञानं वर्तते। तादृशम् अज्ञानं यावत्पर्यन्तं वर्तते तावत्पर्यन्तं घटोऽस्ति इति व्यवहारः मया कर्तुं न शक्यते। तर्हि घटोऽस्ति इति घटविषयकव्यवहारप्रतिबन्धकं यत् अज्ञानं तादृश अज्ञाननिवर्तनयोग्यत्वमेव वृत्तेः घटाकारत्वम्। वृत्तेः घटाकारत्वं वर्तते इत्युक्ते घटोऽस्ति इत्यादि घटविषयकव्यवहारप्रतिबन्धकीभूतं यद् घटाज्ञानं तादृश अज्ञाननिवर्तनयोग्यत्वं वृत्तेस्तदाकारत्वम् इति एकं। द्वितीयं तत् सन्निकृष्टकरणजन्यत्वं वा। तत् या वृत्तिः यद्विषयसन्निकृष्टकरणजन्या सा तदाकारा। इदानीं या वृत्तिः घटसन्निकृष्टकरणजन्या सा वृत्तिः घटाकारा इति वक्तुं शक्यते। पश्यन्तु, या वृत्तिः विषयस्य अस्तीति व्यवहारप्रतिबन्धक अज्ञाननिवर्तनयोग्या सा तदाकारा इति प्रथमः इति प्रथमं समाधानम्। अन्यदपि वृत्तेस्तदाकारत्वं नाम किमिति खलु प्रश्नः। प्रथमतः किं वक्तव्यं? या वृत्तिः विषयस्य अस्तीति व्यवहारप्रतिबन्धक अज्ञाननिवर्तनयोग्या सा तदाकारा इत्युक्ते वृत्तिः घटाकारा इति कदा वक्तुं शक्यते? यदि सा वृत्तिः घटस्य अस्तीति व्यवहारप्रतिबन्धकं यत् अज्ञानं तादृश अज्ञाननिवर्तनयोग्या तर्हि सा वृत्तिः घटाकारा इति वक्तुं शक्यते। एवमेव द्वितीयं किमस्ति? तत् सन्निकृष्टकरणजन्यत्वम् इति। इत्युक्ते या वृत्तिः यद्विषयसन्निकृष्टकरणजन्या इत्युक्ते घटाकारा वृत्तिः इति कदा वक्तुं शक्यते? यदि घटसन्निकृष्टकरणजन्या सा वृत्तिः तर्हि सा वृत्तिः घटाकारा इति वक्तुं शक्यते इति आशयः अस्ति। पश्यन्तु, इति चेत् न अस्तीत्यादि तद्विषयकव्यवहारप्रतिबन्धक अज्ञाननिवर्तनयोग्यत्वस्य तत्सन्निकृष्टकरणजन्यत्वस्य वा तदाकाररूपत्वात् फुल स्टॉप स्थापनीयम्। तदुभयञ्च स्वकारणाधीनस्वभावविशेषात् इति। का वृत्तिः कीदृशम् अज्ञानं निवर्तयति इत्यत्र किं नियामकम् इत्युक्ते कारणमेव नियामकम्। घटाकारा वृत्तिः घटविषयकम् अज्ञानं निवर्तयति, पटाकारा वृत्तिः पटविषयकम् अज्ञानं निवर्तयति, अथवा घटाकारा वृत्तिः घटसन्निकृष्टकरणजन्या, पटाकारा वृत्तिः पटसन्निकृष्टकरणजन्या। तर्हि एतादृशी योग्यता कथम् आगता इत्युक्ते कारणं किञ्चित् कारणविशेषः तत्र नियामकः वर्तते। स्वकारणाधीनस्वभावविशेषस्तत्र नियामको वर्तते। इतः परम् एका पङ्क्तिरस्ति, न च आत्माश्रयः निवृत्तिजननस्वरूपयोग्यतया फलोपधानस्य साध्यत्वेन स्व अनपेक्षणात् इति अस्ति। अस्याः पङ्क्तेः अर्थः मया सम्यक् न गृहीतः अस्ति। कथम् आत्माश्रयो भवति, कथं तस्य समाधानम् इति मया सम्यक् न ज्ञातमस्ति। अहं मम आचार्यं पृष्ट्वा अस्याः पङ्क्तेः अर्थं पश्चात् कथयिष्यामि। इदानीं तु तद् किञ्चित् उल्लेखं कृत्वा स्थापयन्तु कुत्रचित्, इयम् अस्याः पङ्क्तेः समन्वयः न कृतः इति। अनन्तरं तत् पश्यामः। यदा मया उत्तरं ज्ञायते अहं तदत्र निरूपयामि। तर्हि एतावत्पर्यन्तं किं जातं? वृत्तेस्तदाकारत्वं नाम किम् इति प्रश्नं कृत्वा न्यायामृतकारैरेव केचन विकल्पाः प्रदर्शिताः, तेषु दूषणं च अभिहितं। सिद्धान्तिभिः दूषणस्य परिहारार्थं यत्नः न कृतः, किन्तु प्रकारान्तरेण वृत्तेस्तदाकारत्वं निरूपितं यच्च निर्दुष्टं वर्तते। तर्हि एकः विषयः इतोपि समाप्तः। इदानीं पुनः प्रकारान्तरेण प्रश्नः क्रियते। इतः परं कः प्रश्नः इत्युक्ते, दृश्यस्य अध्यासः। तत्र तावत् वेदान्तशास्त्रदृष्ट्या शास्त्रीयव्यवहारः यदा क्रियते
तदानीं पदार्थद्वयम् अभ्युपगम्य सर्वोऽपि वाग्व्यापारः क्रियते। पदार्थो द्विविधः, दृक् दृश्यञ्च। दृक् इत्युक्ते प्रकाशकं चैतन्यम् इत्याशयः। तत्र यत् अध्यस्तं तत् दृश्यम् इति। दृग्विषयः दृश्यं, दृशि अध्यस्तं दृश्यम् इति। चिदध्यस्तत्वं दृश्यत्वम् इति अस्माभिः तत्र दृश्यत्व हेतौ अपि पठितं वर्तते। इदानीं तां प्रक्रियां स्वीकृत्य कश्चित् प्रश्नः क्रियते। दृशि विषयस्य अध्यासः वेदान्तिना स्वीकृतो वर्तते। स्वीकृतो वा? सत्यं स्वीकृतः। दृशि दृश्यस्य अध्यासः वेदान्तिना स्वीकृतः। तत्र न्यायामृतकारैः प्रश्नः क्रियते, विषयदृक् जीवचैतन्यं वा ब्रह्मचैतन्यं वा? विषयप्रकाशकं किमिति? दृक् इत्युक्ते प्रकाशकं चैतन्यम् इति। विषयदृक् जीवचैतन्यं वा ब्रह्मचैतन्यं वा इति प्रश्नः क्रियते। विकल्पः क्रियते। उभयत्रापि दोषः प्रदर्शयितुं शक्यते न्यायामृतकारैः। कः दोषः इत्युक्ते पश्यन्तु, प्रथमं पक्षं यदि स्वीकुर्मः इत्युक्ते विषयदृक् जीवचैतन्यम् इति यदि पक्षः स्वीक्रियते तर्हि कः क्लेशः इत्युक्ते जीवचैतन्ये विषयाः अध्यस्ताः सन्ति वा? न, विषयास्तु ब्रह्मचैतन्ये अध्यस्ताः सन्ति। विषयदृक् जीवचैतन्यम्, विषयस्य अध्यासः ब्रह्मचैतन्यम्। तर्हि दृग्दृश्ययोः आध्यासिकसम्बन्धः भवेत्, अन्यथा दृक् पदार्थेन दृश्यं नैव प्रकाशयितुं शक्येत इति नियमः वर्तते। दृग्भूतं यत् चैतन्यं तेन चैतन्येन सह सम्बद्धः यः विषयः सः विषयः भासते इति नियमः वर्तते। इदानीं किं दृशि यत् अध्यस्तं तदेव तेन पदार्थेन भास्यते इति नियमः वर्तते। यदि भवता उच्यते विषयदृक् जीवचैतन्यं, तर्हि अहं पृच्छामि विषयदृक् जीवचैतन्यम् इति अस्तु नाम विषयाः जीवे अध्यस्ताः न वा इति उच्यताम्। विषयास्तु अन्यत्र अध्यस्ताः, तर्हि विषयदृक् जीवचैतन्यम् इति वदति चेत् कः दोषः इत्युक्ते आध्यासिकसम्बन्धः अपेक्षितः इति यत् पूर्वमुक्तं तद् गतम् इदानीं। यतोहि विषयदृक् जीवचैतन्यं तत्र तु दृश्यं नैव अध्यस्तं वर्तते। तर्हि कथम् अनयोः दृग्दृश्यभावः स्यात्? आध्यासिकसम्बन्धः अस्ति चेदेव खलु दृशा चैतन्येन दृश्यं प्रकाश्येत। प्रकृते तथा नास्ति एव। किञ्च अन्योपि क्लेशः, विषयदृक् जीवचैतन्यमित्युच्यते चेत् जीवो नाम कः? जीवो नाम अवच्छिन्नं चैतन्यं। जीवः नाम शुद्धं चैतन्यं न, अवच्छिन्नं चैतन्यं जीवः इत्युच्यते। तर्हि जीवः अवच्छिन्न चैतन्यम् इत्युक्ते जीवः अपि कल्पितः इत्याशयः। शुद्धं ब्रह्म एकम् अकल्पितं वर्तते। जीवचैतन्यं वा ईश्वरचैतन्यं वा कल्पितमेव। तर्हि जीवचैतन्यमपि कल्पितं वर्तते। पश्यतु, विषयदृक् जीवचैतन्यं, जीवचैतन्यं शुद्धं ब्रह्म न, जीवचैतन्यं तु अवच्छिन्नचित् स्वरूपं वर्तते। तर्हि अवच्छिन्नचित् स्वरूपत्वादेव जीवस्य कल्पितत्वं वर्तते। जीवस्य कल्पितत्वं वर्तते इत्युक्ते अधिष्ठानत्वं न संभवति, यतोहि सत्यस्यैव अधिष्ठानत्वं। तर्हि जीवः कल्पितः, तस्य अधिष्ठानत्वं न संभवति, तस्मिन् विषयाणाम् अध्यासोऽपि न संभवति। तर्हि आध्यासिकसम्बन्धस्तन्त्रम् इति यदुक्तं तदिदानीं वक्तुं न शक्यते। तर्हि अस्तु, अन्यत् एकं कुर्मः। विषयदृक् जीवचैतन्यं भवतु, अध्यासस्तु ब्रह्मचैतन्ये इति भवतु। विषयदृक् जीवचैतन्यम्, अध्यासः ब्रह्मचैतन्ये इति वक्तुं शक्यते वा इत्युक्ते पुनरपि क्लेशः। किमर्थमिति पश्यन्तु, सम्यक् सूक्ष्मरीत्या चिन्तनीयम्, अन्यथा पङ्क्तिसमन्वयो न भवति। यदि दृक् जीवः जीवचैतन्यं, तर्हि ब्रह्म अपि दृग्भिन्नत्वात् दृश्यकोटौ अन्तर्भवति। सम्यक् आलोचयन्तु, विषयदृक् यदि जीवचैतन्यं तर्हि दृग्भिन्नं सर्वं दृश्यमिति उच्यते। तर्हि जीवभिन्नं ब्रह्म अपि दृश्यकोटौ अन्तर्भवति। ब्रह्मणः अपि दृश्यत्वापत्तिः स्यात्। तर्हि इदानीं भवता किमुक्तं? जीवचैतन्यं विषयदृक्, अध्यासस्तु ब्रह्मणि।
तर्हि ब्रह्म दृश्यं तर्हि दृश्यस्य दृश्ये अध्यासः इति जातम् इदमपि न उचितम् इति क्लेशः अस्ति पश्यन्तु अहं पङ्क्तिं पठामि ननु दृशि विषयाध्यास स्वीकर्तुः दृशि विषयाध्यास स्वीकर्ता वेदान्ति तस्य मते इति दृशि विषयस्य अध्यासो भवति इति येन स्वीक्रियते त्वया वेदान्तिना तव मते जीवचैतन्यं वा विषयदृक् ब्रह्मचैतन्यं वा इति द्वेधा विकल्पः नाद्यः इत्युक्ते जीवचैतन्यं विषयदृक् इति न वक्तव्यं तदानीं क्लेशः भवति कः क्लेशः भवति जीवे अवच्छिन्नचित्स्वरूपे कल्पिते अध्यास अयोगात् भोः जीवचैतन्यं नाम अवच्छिन्नचैतन्यम् अवच्छिन्नचैतन्यं तु कल्पितं कल्पितम् इत्युक्ते मिथ्या तर्हि मिथ्याभूते तस्मिन् अन्यः मिथ्यापदार्थः अध्यस्तः इति वक्तुं शक्यते वा यत्र अध्यासो वक्तव्यः तस्य अधिष्ठानस्य सत्यत्वं किल अपेक्षितं कल्पिते जीवे विषयाः अध्यस्ताः इति स्वीकर्तुं न शक्यते तर्हि अस्तु एतद् दोषपरिहारार्थं किं वक्तव्यं विषयदृक् जीवचैतन्यमेव अध्यासस्तु ब्रह्मचैतन्ये इति भवतु ब्रह्मचैतन्यं तु कल्पितं न इति अग्रिमः प्रश्नः न च विषयदृक् जीवचैतन्यमेव अध्यासस्तु ब्रह्मचैतन्ये इति न च वाच्यं कुतः भोः पूर्वोक्तरीत्या यदि विषयदृक् जीवचैतन्यं तर्हि ब्रह्म दृश्यकोटौ गतं तर्हि दृश्ययोः एव परस्परम् अध्यासो जातः इति स्यात् ब्रह्म अपि दृश्यं विषयाः तत्र दृश्ये ब्रह्मणि अध्यस्ताः इत्युक्ते किं प्रयोजनं तेन पूर्वोक्तः नियमस्तु गतः सत्ये अधिष्ठाने दृग्भूते अध्यासः वक्तव्यः किन्तु प्रकृते तु जीवभिन्ने ब्रह्मणि दृक् जीवचैतन्यं तद्भिन्नं ब्रह्मचैतन्यम् अतः ब्रह्मणः अपि दृश्यत्वं वर्तते तर्हि दृश्ययोरेव अध्यासः त्वया स्वीकृतः इति अनिष्टापत्तिः तव मते स्यात् इति उच्यते न च विषयदृक् जीवचैतन्यमेव अध्यासस्तु ब्रह्मचैतन्ये इति वाच्यं दृश्ययोरेवाध्यासिकसम्बन्धापत्तेः अध्यस्त अधिष्ठानयोः उभयोरपि दृग्भिन्नत्वादिति अधिष्ठानं ब्रह्मचैतन्यम् अध्यस्ताः घटपटादिविषयाः उभयोरपि दृश्यत्वमेव वर्तते सम्यक् तर्हि दृश्ययोरेव परस्परम् अध्यासः स्यात् अध्यस्त अधिष्ठानयोः उभयोरपि दृग्भिन्नत्वात् दृश्यत्वमेव तर्हि प्रथमः विकल्पः स्वीकर्तुं न शक्यते इत्युक्ते विषयदृक् जीवचैतन्यम् इति स्वीकर्तुं न शक्यते तर्हि विषयदृक् ब्रह्मचैतन्यम् इति भवितुमर्हति वा इति प्रश्नः विषयदृक् ब्रह्मचैतन्यं तदपि न इति उच्यते अत एव न द्वितीयोऽपि पश्यन्तु अत एव पूर्वोक्त युक्तेरेव पूर्वं किमुक्तं दृश्ययोरेव अध्यासः इति स्यात् तर्हि तद्वत् प्रकृते द्वितीयः पक्षः स्वीक्रियते चेदपि अयमेव दोषो भवति द्वितीयः पक्षः कः ब्रह्मचैतन्यं विषयदृक् इति इदानीं ब्रह्मचैतन्यमपि दृश्यकोटौ अन्तर्भवति इति कथं वक्तव्यम् इत्युक्ते भवन्तः यदि दृश्यत्वहेतुं पठितवन्तः स्युः तर्हि तत्र किं नाम दृश्यत्वम् इति प्रश्नं कृत्वा प्रथमः विकल्पः आसीत् वृत्तिव्याप्यत्वम् इति ब्रह्म वृत्तिव्याप्यत्वं दृश्यत्वम् इति प्रथमः विकल्पः तथा सति अनुमानप्रयोगो भवति विमतं मिथ्या वृत्तिव्याप्यत्वात् इति किन्तु एवम् अनुमानप्रयोगः क्रियते चेत् ब्रह्मणि व्यभिचारो भवति इति उच्यते कुतः ब्रह्मणि अपि वृत्तिव्याप्यत्वं वर्तते इति ब्रह्मणि वृत्तिव्याप्यत्वं वर्तते वा वृत्तिविषयत्वं वर्तते वा इत्युक्ते वर्तते तत्त्वमस्यादि महावाक्यजन्या या अखण्डाकारान्तःकरणवृत्तिः तादृशवृत्तिविषयत्वं ब्रह्मणि वर्तते तर्हि ब्रह्मणि वृत्तिविषयत्वं वर्तते इति कृत्वा ब्रह्मणोऽपि दृश्यत्वं स्यात् इति स्वीकृत्य अत्र वक्तव्यं ब्रह्मणि विषयस्य अध्यासः चेदपि दृश्ये ब्रह्मणि दृश्यानां विषयाणाम् अध्यासः स्यात् इति क्लेशः दृश्यत्वं तु कथं वक्तव्यम् इत्युक्ते वेदान्तजन्यवृत्तिविषयत्वं ब्रह्मणि वर्तते इति कथञ्चित् अयं प्रश्नः उपपादनीयो वर्तते वस्तुतः दुर्बलः प्रश्नः समीचीनः प्रश्नो नास्ति अत एव न द्वितीयोऽपि अत एव इत्युक्ते दृश्ययोरेव आध्यासिकसम्बन्धापत्तेरेव द्वितीयः पक्षः अपि न स्वीकर्तव्यः कुतः ब्रह्मणोऽपि कल्पितत्वेन तत्र अध्यास अयोगाच्च ब्रह्मणः कल्पितत्वम् इत्युक्ते दृश्यत्वेन हेतुना ब्रह्मणः अपि कल्पितत्वम् आयाति कल्पितत्वं नाम मिथ्यात्वं
दृश्यत्वं कथम् आगच्छति इत्युक्ते वेदान्तजन्यवृत्तिविषयत्वम् इदमेव दृश्यत्वम् इति स्वीकृत्य ब्रह्मणोऽपि कल्पितत्वेन तत्र अध्यास अयोगाच्च इति मध्ये अवान्तरशङ्का भोः जीवचैतन्यं विषयदृग्वा ब्रह्मचैतन्यं विषयदृग्वा इति त्वया उच्यते। अहं किं वदामि, शुद्धचैतन्यमेकं वर्तते खलु, जीवेश्वर अनुस्यूतं शुद्धचैतन्यमेकं वर्तते, तदेव अध्यास अधिष्ठानम् इति भवतु। तत्र अवच्छेदकम् अविद्या वा अन्तःकरणं वा इति स्वीक्रियते चेत् तत्र जीवत्वव्यवहारः ईश्वरत्वव्यवहारः इति सर्वोऽपि जीवो वा ईश्वरो वा सर्वोऽपि सोपाधिकः। कश्चित् उपाधिरस्ति इति कृत्वा चैतन्यस्य यदा उपाधिसम्बन्धो भवति तदानीम् उपहितं चैतन्यमिति नूतनं किञ्चित् शुद्धे चैतन्ये कल्पितं भवति इति आशयो वर्तते। सम्यक्। तर्हि इदानीं कश्चित् मध्ये पूर्वोक्तस्य प्रश्नस्य समाधानं कर्तुम् इच्छन् एवं वदति, शुद्धं चैतन्यम् एकमेव, तदेव च अधिष्ठानं, तत्र अवच्छेदकम् अविद्यादिकं, तच्च अवच्छेदकं विशेषणरूपं न किन्तु उपाधिरूपम् अवच्छेदकम्, अतः कार्यान्वयित्वं नास्ति। तर्हि किं जातम्, अवच्छेदकं यत् अविद्यादिकं तस्य अविद्यादेः अधिष्ठानत्वं नास्ति, अधिष्ठानकोटौ तन्नान्तर्भवति। विशेषणं चेत् कार्यान्वयित्वम्, उपाधिश्चेत् कार्य अनन्वयी व्यावर्तको धर्मः उपाधिः। तर्हि अविद्यादिकम् उपाधिः, अतः तेषाम् अविद्यादीनाम् अधिष्ठानकोटौ प्रवेशो नास्ति। तर्हि तदेव शुद्धं चैतन्यम् एव उपाधिवशात् तदेव च जीवशब्देन ब्रह्मशब्देन च व्यपदिश्यते उपाधिविशेषात्। तत्र पंक्तौ मम पुस्तके पंक्तौ दोषः अस्ति, प्राक् एव कुत्रचित् फुल स्टॉप स्थापितं, किन्तु पंक्तिः कीदृशी भवेत्, तदेव च जीवशब्देन ब्रह्मशब्देन च व्यपदिश्यते उपाधिविशेषात्, अत्र फुल स्टॉप भवेत्। मम पुस्तके कुत्रचित् पूर्वमेव तत् फुल स्टॉप अस्ति, तथा नास्ति। तर्हि किं जातं, शुद्धं चैतन्यम् एकमेव, तदेव अधिष्ठानं, तत्र अवच्छेदकम् अविद्यादिकं न अधिष्ठानकोटौ प्रविशति, तदेव च जीवशब्देन ब्रह्मशब्देन च व्यपदिश्यते उपाधिविशेषात्। तथा च किं जातं, जीवचैतन्यस्य दृक्त्वेपि दृशि अध्यासः न अनुपपन्नः। शुद्धचैतन्येव अध्यासः स्वीक्रियताम्, जीवचैतन्यं दृग्भूतं, जीवचैतन्यस्य दृक्त्वं वर्तताम्, जीवचैतन्यस्य दृक्त्वे अपि दृशि अध्यासः न अनुपपन्नः वर्तते इति केनचित् समाधानं वक्तुं प्रयत्नः कृतः। न्यायामृतकाराः तत् खण्डयन्ति इति न च वाच्यं। कुतः न च वाच्यं, भोः इदानीं शुद्धचैतन्य अध्यासः इति उच्यते चेत् शुद्धचैतन्यं तु ब्रह्मसाक्षात्कारपर्यन्तम् आवृतमेव वर्तते। शुद्धचैतन्यं ब्रह्मसाक्षात्कारपर्यन्तम् आवृतमेव वर्तते। तर्हि जगदान्ध्यप्रसङ्गः इति किमपि कदापि न भासेत इति। पश्यन्तु, इदं सम्यक् ज्ञातव्यं, जगदान्ध्यप्रसङ्गः इति दोषः उच्यते। जगदान्ध्यप्रसङ्गः इत्यस्य कोऽर्थः, यावत्पर्यन्तं तत्त्वसाक्षात्कारो न भवति तावत्पर्यन्तं किमपि न भासेत। कुतः, यस्मिन् चैतन्ये विषयः अध्यस्तो वर्तते इत्युक्ते जीवचैतन्येव अध्यस्तो वर्तते, किन्तु जीवस्य यः उपाधिः सः अधिष्ठानकोटौ नास्ति इति तेन उपपादितम्। जीवस्य उपाधिः अविद्यादिकम् उपाधिः किल, अतः कार्यान्वयित्वं नास्ति, अधिष्ठानकोटौ तेषां प्रवेशो नास्ति, अतः तस्मिन्नेव चैतन्य अध्यासः स्वीक्रियताम् इति तेन उक्तं। किन्तु तत् यत् चैतन्यं वर्तते तत्तु ब्रह्मसाक्षात्कारं, यावत्पर्यन्तं ब्रह्मसाक्षात्कारो न भवति तावत्पर्यन्तम् आवृतं वर्तते। तर्हि कदापि किमपि न भासेत, जगदान्ध्यप्रसङ्गः इति दोषस्य नाम। एतावत्पर्यन्तं न्यायामृतकाराणां प्रश्नः वर्तते। पश्यन्तु, मध्ये मध्ये तैरेव समाधानं कृत्वा तदुपरि प्रश्नं कृत्वा पक्षः, स्वकीयः पक्षः दृढः यथा स्यात् तथा क्रियते। अहं सर्वम् आदितः पठामि, पङ्क्तिसमन्वयः जातः न वा इति पश्यन्तु। ननु दृशि विषय अध्यास स्वीकर्तुः जीवचैतन्यं वा विषयदृक् ब्रह्मचैतन्यं वा नाद्यः, जीवे अवच्छिन्नचित्स्वरूपे कल्पिते अध्यास अयोगात्, न च विषयदृक् जीवचैतन्यमेव
अध्यासस्तु ब्रह्मचैतन्ये इति वाच्यम् दृश्ययोरेव आध्यासिकसम्बन्धापत्तेः अध्यस्त अधिष्ठानयोः उभयोरपि दृग्भिन्नत्वात् अत एव न द्वितीयोऽपि ब्रह्मणोऽपि कल्पितत्वेन तत्र अध्यास अयोगाच्च न च शुद्धचैतन्यमेकमेव तदेव अधिष्ठानं सॉरी एवं न पठनीयं न च इति बहु दूरे अस्ति खलु न च शुद्धचैतन्यमेकमेव तदेव अधिष्ठानं तत्र अवच्छेदकम् अविद्यादिकं न अधिष्ठानकोटौ प्रविशति तदेव च जीवशब्देन ब्रह्मशब्देन च व्यपदिश्यते उपाधिविशेषात् तथा च जीवचैतन्यस्य दृक्त्वेपि दृशि अध्यासः न अनुपपन्नः इति वाच्यम् शुद्धचैतन्यस्य आसंसारम् आवृतत्वेन जगदान्ध्यप्रसङ्गात् इति चेत् न इतः परं समाधानं सम्यक् ज्ञातव्यम् भोः आसंसारं शुद्धचैतन्यम् आवृतं वर्तते इति त्वया उच्यते सम्यक् किन्तु किञ्चिदवच्छेदेन आवरणभङ्गः तदा तदा भवति यदा घटाकारावृत्तिर्जायते तदानीं घटावच्छेदेन आवरणभङ्गो भवति तदानीमेव घटो भासते अवगतं वा मूलाज्ञानं सर्वांशेन न निवर्तते चेदपि केनचिदंशेन तस्य निवृत्तिः अवश्यम् अभ्युपेया वर्तते इति समाधानं जगदान्ध्यप्रसङ्गः नास्ति यावत्पर्यन्तं ब्रह्मसाक्षात्कारो न भवति तावत्पर्यन्तम् इदं चैतन्यम् आवृतमेव वर्तते अतः किमपि कदापि न भासेत इति न वृत्तिदशायां किञ्चित् विषयावच्छेदेन आवरणभङ्गो भवति तर्हि सः विषयः तेन चैतन्येन अभिव्यक्तचैतन्येन अभिव्यज्यते इति कथने कोऽपि दोषो नास्ति इति पश्यन्तु मूलाविद्यानिवृत्त्यभावेन सर्वतः आवरण अभिभव अभावे अपि मूलाविद्या न निवृत्ता मूलाविद्यायाः निवृत्तिः कदा ब्रह्मसाक्षात्कारेण एव भवेत् यदा ब्रह्मसाक्षात्कारः तदानीमेव मूलाविद्यायाः निवृत्तिः किन्तु मूलाविद्यानिवृत्तिर्न जाता इति कृत्वा सर्वतः आवरणम् अभिभूतं वा न सर्वतः आवरणस्य अभिभवो न जातश्चेदपि घटाद्यवच्छेदेन आवरण अभिभवात् आन्ध्यविरहोपपत्तेः जगदान्ध्यं तु नास्ति इति वक्तुं शक्यते घटावच्छेदेन आवरणभङ्गो जातः तर्हि घटः प्रकाशते पटावच्छेदेन आवरणभङ्गो जातः तर्हि पटः प्रकाशते मूलाज्ञाननिवृत्तिर्नास्ति इति कृत्वा सर्वतः आवरण अभिभवो जातः इति मया न उच्यते सर्वतः आवरण अभिभवो न जातश्चेदपि घटाद्यवच्छेदेन आवरण अभिभवो भवति अतः जगदान्ध्यं स्यात् इति जगदान्ध्यं त्वया न आपादनीयं तदा तदा सः सः विषयः प्रकाशते इत्युक्ते घटाद्यवच्छेदेन ब्रह्मैव भासते तत्काले घटाद्यवच्छेदेन ब्रह्मैव भासते पटाद्यवच्छेदेन तत्रत्यं तदवच्छेदेन आवरणनिवृत्तिः इत्युक्ते ब्रह्मस्फुरणं तदा भवति घटः पटः इति केचन पदार्थाः तदा तदा भासन्ते जगदान्ध्यं नास्ति इति वेदान्तिना समाधानम् उच्यते एतदुपरि समीचीनः प्रश्नः तर्हि घटावच्छेदेन आवरणभङ्गो जातः चेत् इदानीं ब्रह्मस्फुरणमस्ति सर्वांशेन आवरणभङ्गो न जातश्चेदपि घटाद्यवच्छेदेन आवरणस्य अभिभवो जातः इत्युक्ते तदवच्छेदेन ब्रह्मस्फुरणम् अस्ति न वा इत्युक्ते अस्ति इति वक्तव्यं तर्हि इदानीमपि अस्माकं ब्रह्मस्फुरणम् अस्ति इत्याशयः इदानीं यदा अहं घटं पश्यामि घटावच्छेदेन अज्ञानम् अभिभूतमिति कृत्वा ब्रह्म स्फुरति घटो भाति इति अस्ति खलु व्यवहारः तत्र घटो भाति इत्यत्र भा धात्वर्थः कः ब्रह्मैव चैतन्यमेव तत्र स्वप्रकाशं चैतन्यं भासते तर्हि इदानीमपि ब्रह्मस्फुरणमस्ति चेत् चरमवृत्तेः का अपेक्षा तत्त्वमस्यादि महावाक्यजन्या अखण्डाकारा चरमवृत्तिः किमर्थमपेक्षिता इदानीमपि ब्रह्म ज्ञायते एव खलु मया इति न्यायामृतकारैः प्रश्नः कृतः ननु तर्हि इत्युक्ते यदि घटावच्छेदेन आवरणभङ्गो जायते घटो भाति इति उच्यते तर्हि इदानीमपि ब्रह्मस्फुरणे चरमवृत्तिवैयर्थ्यं चरमवृत्तेर्वैयर्थ्यमेव चरमवृत्तिः किमर्थमपेक्षिता इदानीमपि ब्रह्मस्फुरणमस्ति खलु पश्यन्तु तत्र अग्रिमपदे भवतां पुस्तके कथमस्ति इति अहं न जानामि तत्र परिष्कारः अपेक्षितः अधिकभागेऽपि इति यदि लिखितमस्ति
तर्हि तत् अधिकभानेऽपि इति कर्तव्यम्। अधिकभानेऽपि तस्य स्फुरणात्। पश्यन्तु, अखण्डाकारवृत्तौ को विशेषः इत्युक्ते ब्रह्ममात्रं विषयः। इदानीं तु घटोऽपि विषयः ब्रह्मस्फुरणमपि अस्ति। इदानीं ब्रह्मस्फुरणमस्ति, तेन सह अधिकं घटादिकमपि भाति। चरमवृत्तौ तु ब्रह्ममात्रं भाति। इदमेव वैलक्षण्यम्। अधुनापि ब्रह्म भाति, तदानीमपि ब्रह्म भाति। किं वैलक्षण्यम् इत्युक्ते इदानीम् अधिकं भानमस्ति, तदानीम् अधिकं भानम् इत्युक्ते ब्रह्मापेक्षया अधिकं घटादिकमपि अधुना प्रतीयते। तत्र चरमवृत्तौ तु ब्रह्ममात्रं विषयः। इदमेव वैलक्षण्यम्। किन्तु अधिकभानेऽपि ब्रह्मस्फुरणं तु अस्ति एव, तन्नास्ति इति न वक्तव्यम् इति न्यायामृतकाराः वदन्ति। ननु तर्हि इदानीमपि ब्रह्मस्फुरणे चरमवृत्तिवैयर्थ्यम्, अधिकभानेऽपि तस्य स्फुरणात्। अधिकं भानम् अस्ति, अस्तु नाम घटपटादिकं भासते, किन्तु तद्भाति न वा? ब्रह्मणः स्फुरणमस्ति न वा? ब्रह्मस्फुरणमस्ति, अधिकभानेऽपि तस्य स्फुरणात्। पश्यन्तु, अखण्डा न हि अखण्डार्थ वेदान्तजन्यायां वृत्तौ भावो वा अभावो वा विशेषणम् उपलक्षणं वा प्रकारः प्रकाशते। तत्र अखण्डाकारवृत्तौ यत्किमपि प्रकारतया नैव भासते। ब्रह्मणि कोऽपि अंशः प्रकारतया वा न भासते। किमर्थं? किमपि विशेषणं तत्र न प्रविष्टं, किमपि उपलक्षणं तत्र न प्रविष्टं। भावो वा अभावो वा यत्किमपि विशेषणम् उपलक्षणं वा प्रकारतया तत्र न भाति। अवगम्यते वा? तर्हि तत्र यादृशं ब्रह्म भाति, तादृशं ब्रह्म अत्रापि भाति। घटपटादिकम् अधुना घटपटादिकमपि भाति, ब्रह्मापि भाति, किन्तु घटः ब्रह्मणि प्रकारतया भाति इति नास्ति। घटः घटत्वं तयोः सम्बन्धः इति पृथक् ध्यानमस्ति, ब्रह्मस्फुरणं पृथक् वर्तते। तर्हि यादृशं ब्रह्म अखण्डाकारवृत्तौ विषयः, तादृशम् एव ब्रह्म अधुनापि विषयः। अधुनापि ब्रह्मणि कश्चित् प्रकारतया भाति इति नास्ति। घटः इति अधिकः कश्चित् पदार्थो भाति, सः ब्रह्मणि प्रकारतया भाति इति नास्ति इति अत्र वक्तुम् इच्छन्ति। ननु तर्हि इदानीमपि ब्रह्मस्फुरणे चरमवृत्तिवैयर्थ्यम्, अधिकभानेऽपि तस्य स्फुरणात् न हि अखण्डार्थ वेदान्तजन्यायां वृत्तौ भावः अभावो वा विशेषणम् उपलक्षणं वा प्रकारः प्रकाशते इति एतावत्पर्यन्तं प्रश्नः। इति चेत् न, भोः चरमवृत्तेः साफल्यं वर्तते एव। कुतः इत्युक्ते इदानीं ब्रह्ममात्रं भाति इति नास्ति, कश्चित् विषयः तेन सह भाति। यः विषयः भाति सः ब्रह्मणः अवच्छेदकः भवत्येव। केवलं ब्रह्मभानं नास्ति इदं, घटोऽपि भाति ब्रह्म अपि स्फुरति इति खलु स्थितिः। तर्हि इदं ज्ञानम् उपाधिविषयकम् एव। पश्यन्तु, चरमवृत्तिः किमर्थम् अपेक्षिता इत्युक्ते अज्ञाननिवृत्त्यर्थम् अपेक्षिता। ब्रह्मणि अज्ञाननाशाय वृत्तिव्याप्यत्वम् इष्यते। अखण्डाकारान्तःकरणवृत्त्या किं क्रियते? अज्ञानं निवर्तते, तया वृत्त्या अज्ञानं निवर्त्यते इति वक्तव्यम्। अज्ञानस्य निवृत्तिं प्रति सा वृत्तिः कारणम्। इदानीमपि ब्रह्मस्फुरणमस्ति, किन्तु अज्ञाननिवृत्तिरस्ति वा? घटविषयक अज्ञाननिवृत्तिः स्यान्नाम किञ्चिदवच्छेदेन अज्ञाननिवृत्तिरस्ति, किन्तु सर्वतः आवरण अभिभवः अपेक्षितः किल? तत्र नियमः अस्ति, ज्ञानाज्ञानयोः समानविषयकत्वेन निवर्त्य निवर्तकभावः। इदमस्माभिः द्रष्टुं शक्यते। घटज्ञानेन घटाज्ञानमेव निवर्तते, घटज्ञानेन पटाज्ञानं न निवर्तते। तर्हि समानविषयकत्वम् अपेक्षितम्। इदानीं यत् ब्रह्मस्फुरणं तत्र उपाधिरपि विषयः, घटोऽपि विषयः, ब्रह्म अपि विषयः। तर्हि उपाधिविषयकम् इदं ज्ञानं जातम्। अस्माकं निवर्तकज्ञानं कीदृशम् अपेक्षितम्? उपाध्यविषयकं ज्ञानम् अपेक्षितम् अस्ति। उपाध्यविषयकत्वे सति उपहितविषयकत्वं ज्ञानस्य अस्ति चेत् समानविषयकत्वं ज्ञानाज्ञानयोः आगच्छति। पश्यन्तु, अज्ञानस्य एवं रूपेण दृश्यत्वहेतौ निरूपणमस्ति। अज्ञानस्य कः विषयः? अज्ञानम् अज्ञानोपहितं च। अखण्डाकारवृत्तेः कः विषयः? वृत्तिः वृत्त्युपहितं च। तर्हि समानविषयकत्वं नास्ति खलु? कथं तयोः निवर्त्य निवर्तकभावः इति प्रश्नः।
तत्र उत्तरम् उक्तं भामतीकारैः अज्ञानं वा वृत्तिर्वा ब्रह्मणः उपाधिः उपाधिस्तु स्वरूपेण स्वरूपसत्ता केवलम् उपाधेरपेक्षिता न तु भास्यतया विषयकोटिप्रवेशेन इति किञ्चित् वाक्यमस्ति तर्हि किं जातम् उपाधिर्न विषयः उपहितम् एव विषयः ज्ञानस्यापि अज्ञानस्यापि तर्हि अज्ञानस्यापि उपाधिर्विषयो न उपहितं विषयः तर्हि अज्ञानस्य उपाध्यविषयकत्वम् उपहितविषयकत्वं वर्तते एवं वृत्तेरपि उपाध्यविषयकत्वम् उपहितविषयकत्वं वर्तते तर्हि उपाध्यविषयकत्वे सति उपहितविषयकत्वम् उभयोरस्ति समानविषयकत्वम् आगतं तर्हि निवर्त्यनिवर्तकभावः वक्तुं शक्यते इदानीन्तनं यद् ब्रह्मस्फुरणं तत्र उपाध्यविषयकत्वं नास्ति घटपटादयः तत्र बहवः पदार्थाः भासन्ते तर्हि उपाध्यविषयकत्वं तु चरमवृत्तेरेव अस्ति तर्हि तयैव वृत्त्या तत्समानविषयकम् अज्ञानं निवर्तते तर्हि वैयर्थ्यं नास्ति साफल्यं वर्तते चरमवृत्तेरपि साफल्यं वर्तते इति सिद्धान्तिना उच्यते इति चेतन उपाध्यविषयकब्रह्मस्फुरणस्य उपाध्यविषयकब्रह्मस्फुरणस्य चरमवृत्तिप्रयुक्तत्वेन तस्याः साफल्यात् भोः तत्र कोऽपि प्रकारतया न भासते अखण्डाकारवृत्तौ अत्र तु घटपटादिकं भासते अधिकं भासते खलु यावद् भासनीयं ब्रह्म स्फुरति घटपटादिकमपि अधिकं स्फुरति इति तेन उक्तं भोः अधिकं स्फुरति इति प्रकृतेन अपेक्षितम् अखण्डाकारवृत्तौ किमपि अन्यत् न स्फुरति खलु स एव अलङ्कारः तदेव अस्माकम् अपेक्षितम् इति वदन्ति प्रकार अस्फुरणं तु तस्याः भूषणमेव चरमवृत्तौ यः कोऽपि अंशः प्रकारतया न भासते इदं भूषणं न तु दूषणम् इति ज्ञातव्यं न्यायामृतकारैः किं चिन्तितं तत्र किमपि अन्यत् न भासते खलु तर्हि अयमेकः दोषः इति चिन्तितं तत् सः दोषः न तत्तु भूषणम् अलङ्कारः अस्माकम् इदानीन्तनस्फुरणं तथा न तत्र कश्चित् अंशः प्रकारतया भासते इदानीन्तनस्फुरणस्य सप्रकारत्वेन उपाधिविषयत्वात् किञ्च श्रुतिरपि वदति एकधैव अनुद्रष्टव्यम् एकधैव अनुद्रष्टव्यम् इत्युक्ते चिन्मात्र विषयकं ज्ञानम् अपेक्षितं घटोऽपि स्फुरति ब्रह्मापि स्फुरति तावता अज्ञानं निवर्ततामिति न चिन्मा एकधा एव अनुद्रष्टव्यम् एकधैव अनुद्रष्टव्यम् इति अस्ति तर्हि कोऽप्यंशः प्रकारतया न भासेत चिन्मात्र विषयकं ज्ञानं सम्पादनीयम् इति श्रुतेराशयः अस्ति तर्हि तादृशं ज्ञानं किम् इदानीन्तन ब्रह्मस्फुरणं न किन्तु चरमवृत्तिरूपं ज्ञानमेव अपेक्षितम् एकधैव अनुद्रष्टव्यम् इत्यादि श्रुतिबलात् समानविषयज्ञानादेव च अज्ञाननिवृत्तेः अखण्डचिन्मात्रज्ञानस्य मोक्षहेतुत्व अवधारणात् चरमवृत्तिः अस्ति चेदेव ज्ञानाज्ञानयोः समानविषयकत्वं सम्यक् उपपादयितुं शक्यते तादृशज्ञानेनैव चरमवृत्तिरूपज्ञानेनैव अज्ञानस्य निवृत्तिर्भवति ततश्च मोक्षो भवति इति सम्यक् अस्माभिः उपपादितम् एव वर्तते इति एकः विचारः समाप्तः इदानीम् अग्रे कश्चित् अन्यः एव प्रश्नः पूर्वेण सह सम्बन्धो नास्ति कः प्रश्नः इत्युक्ते अन्तःकरणावच्छिन्नं चैतन्यं जीवः इति इदानीम् उक्तं खलु अवच्छिन्नचैतन्यं जीवः तत् स्वीकृत्य एकः प्रश्नः क्रियते अन्तःकरणावच्छिन्नं चैतन्यं जीवः इति त्वया उक्तम् सुषुप्तिकाले तु अन्तःकरणं लीयते इति त्वदीयं मतम् इति अन्तःकरणं लीनम् इदानीम् उत्थानादूर्ध्वम् अन्यदेव अन्तःकरणं स्यात् इदानीं सुषुप्तिकाले अन्तःकरणं लीनम् इत्युक्ते प्रलयो जातः नष्टं तत् तर्हि उत्थानादूर्ध्वम् अन्यदेव अन्तःकरणम् अस्ति चेत् कृतहानि अकृत अभ्यागमप्रसङ्गः इति पश्यन्तु जागरित अवस्थायां मया कश्चित् यागः अनुष्ठितः यागजन्यं पुण्यं यागजन्यम् अपूर्वं मदीये अन्तःकरणे वर्तते किन्तु अधुना अहं सुप्तः अन्तःकरणं नष्टं तर्हि अन्तःकरणधर्मोऽपि गतः इदानीम् उत्थानादूर्ध्वम् अहं यादृशं भोगम् अनुभवामि सुखं वा दुःखं वा तज्जनकम् अदृष्टं मयि नास्त्येव कृतस्य हानिः अकृतस्य स्वीकारो जातः खलु इति प्रश्नः उत्तरं किं भोः अस्माकं मते तत्र सुषुप्त्यवस्थायाम् अन्तःकरणं लीयते इत्युक्ते नश्यति इति न अभिप्रायः कार्यं न करोति इति कारणात्मना तत् तिष्ठति एव
लयो भवति इत्युक्ते स्वरूपेण नास्ति कारणात्मना वर्तते सत्कार्यवादः खलु अस्माभिरङ्गीकृतः तदेव उत्तरमत्र उच्यते पश्यन्तु न च अन्तःकरणावच्छिन्नचैतन्यस्य जीवत्वे सुषुप्तिदशायां तदभावेन सुषुप्तिदशायां तत् अन्तःकरणं नास्ति इति कृत्वा उत्थानादूर्ध्वम् अन्यदेव अन्तःकरणम् आयाति इति कृत्वा कृतहानाद्यापत्तिः इति न च वाच्यं कुतः तदापि अस्य कारणात्मना अवस्थानात् भोः सुषुप्त्यवस्थायाम् अन्तःकरणं स्वरूपेण नास्ति चेदपि कारणात्मना वर्तते तदापि अस्य कारणात्मना अवस्थानात् स्थूल सूक्ष्म साधारणस्य अन्तःकरणस्य उपाधित्वात् जीवस्य उपाधि अन्तःकरणम् इत्युक्ते स्थूलम् अन्तःकरणम् इत्येव न सूक्ष्मरूपेण वर्तमानम् अन्तःकरणमपि जीवस्य उपाधिरेव सुषुप्तिदशायां स्थूलरूपेण अन्तःकरणं नास्ति चेदपि सूक्ष्मरूपेण अन्तःकरणं वर्तते एव इदं विस्तरेण एकस्मिन् अधिकरणे निरूपितमस्ति तदापीते संसारव्यपदेशादित्यस्मिन् सूत्रे अयमर्थः स्पष्टतरः तदधिकरणमेव एतादृश संशयवारणार्थं सुषुप्त्यवस्थायां यदि अन्तःकरणस्य लयो भवति तर्हि कः उत्तिष्ठति स एव उत्तिष्ठति वा अन्यः एव कश्चित् उत्तिष्ठति वा इति संशयस्य समाधानार्थमेव तदधिकरणम् आगतमस्ति मनः किं जातं तत्र अन्यदपि एकम् अधिकरणमस्ति भोः अन्यत् सूत्रं किम् इत्युक्ते स एव तु कर्मानुस्मृतिशब्दविधिभ्यः इत्यपि एकम् अधिकरणम् अस्मिन् विषये एव वर्तते तर्हि तस्मिन् सूत्रे किम् उक्तं तदापीतेः मोक्षपर्यन्तम् अन्तःकरणं तिष्ठत्येव इति सूत्रस्य अर्थः अस्ति विस्तरेण तत्र स्पष्टतरः इति आचार्यैः उच्यते इत्युक्ते अस्माभिः आकरग्रन्थः भाष्यं तत्र द्रष्टव्यमस्ति इदं भवन्तः अनन्तरम् अपि एकवारं पश्यन्तु अधिकरणद्वयं स्मर्तव्यं तदापीते संसारव्यपदेशादिति सूत्रस्य अर्थः ज्ञातव्यः स एव तु कर्मानुस्मृतिशब्दविधिभ्यः इति ज्ञातव्यं सिद्धान्तस्तु अयमेव मोक्षपर्यन्तम् एकमेव अन्तःकरणम् अनुवर्तते सुषुप्तिकाले लयो भवति इत्युक्ते नाशो भवति इति न आशयः स्वरूपेण लीनं चेदपि कारणात्मना अनुवर्तत एव इति अस्ति तर्हि अयमेकः विचारः समाप्तः इतः परं कः विचारः इत्युक्ते वृत्त्युपरक्तचैतन्यं नाम वृत्तिप्रतिबिम्बितचैतन्यम् इति वक्तव्यम् वृत्तिरित्युक्ते अन्तःकरणवृत्तिः अन्तःकरणवृत्तिः चैतन्यस्य प्रतिबिम्बं ग्रहीतुमेव न प्रभवति दर्पणे मुखस्य प्रतिबिम्बो भवति सम्यक् दर्पणस्तत्र उपाधि उपाधेः अपि रूपम् अपेक्षितं यस्य प्रतिबिम्बो भवति तस्यापि रूपम् अपेक्षितम् इदानीम् अन्तःकरणवृत्तिः चैतन्यस्य प्रतिबिम्बं गृह्णाति इत्युक्ते अन्तःकरणवृत्तेः रूपमस्ति वा किमपि नास्ति चैतन्यस्य रूपमस्ति वा नास्ति तर्हि कथं वृत्तिः चैतन्यस्य प्रतिबिम्बं गृह्णाति इति अग्रिमः विचारः अस्ति तं विचारं श्वः पश्यामः वयम् अधुना अत्र समापयामः यदि कोऽपि प्रश्नः अस्ति तर्हि अवश्यं प्रष्टुं शक्यते नास्ति वा अस्माकं सर्वे छात्राः उपस्थिताः भवन्ति खलु यतोहि सर्वेषां नाम न दृश्यते केषाञ्चिदेव दृश्यते किन्तु मिलित्वा उपविष्टाः भवन्ति आमाम् अस्तु तर्हि समापयामः अस्तु आचार्य माया कल्पित मात्रता मुखमृषा द्वैत प्रपंचाश्रयः सत्यज्ञान सुखात्मक श्रुति शिखोत्थाखंडधी गोचरः मिथ्याबंध विधूननेन परमानंदैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।